ॐ अस्मद्गुरुभ्यो नमः यस्मत्परमगुरुभ्यो नमः यस्मत्सर्वगुरुभ्यो नमः श्रीमते रामानुजाय नमः। ॐ आप्यायन्तु माङ्गानि वाक्प्राणश्चक्षुः श्रोत्रमथो बलमिन्द्रियाणि च सर्वाणि सर्वं ब्रह्मोपनिषदम् माहं ब्रह्म निराकुर्यां मा ब्रह्म निराकरोत् निराकरणमस्तु निराकरणमेस्तु तदात्मनि निरते य उपनिषत्सु धर्मास्ते मयि सन्तु ते मयि सन्तु। ॐ शान्तिः शान्तिः शान्तिः। भाष्यं चेत् व्यगृणोत् स्वयं यतिपतिः व्याख्यानवाचां तथा गाम्भीर्यादनवस्थिते मितमतिर्दूरे जनस्तद्गिरां प्रष्टभ्य कथमीश्वरस्य हिननः प्रत्यक्षरूपोदृशां तदभाष्यं स च भाष्यकृत् स च हरिः सम्यक् प्रसीदन्तु नः। पाराशरीयवचःसुधामुपनिषद्दुग्धाब्धिमध्योद्धृताम् संसाराग्निविदीपनव्यपगतप्राणात्मसञ्जीविनीं पूर्वाचार्यसुरक्षितां बहुमतिव्याघातदूरस्थिताम् आनीतां तु निजाक्षरयुषु मनसो भौमः पिबन्तन्वहम्। इदं द्वितीयं मङ्गलाचरणं श्रीभाष्यग्रन्थस्य वर्तते। प्रथमे हि मङ्गलाचरणे भगवतः स्तुतिः कृता भूत्, किंच तत्रैव वस्तु निर्देशोऽपि कृतो भवति। अस्मिन् मङ्गलाचरणे आचार्यस्य स्तुतिः कृता वर्तते। भगवान् रामानुजाचार्यः आचार्यपरम्परामस्तौति, शास्त्रं वक्ति, श्वेताश्वतरोपनिषदि अभिहितं वर्तते। यस्य देवे परा भक्ति यथा देवे तथा गुरौ तस्यैते कथिता ह्यर्थाः प्रकाशन्ते महात्मनः। यत् यस्याधिकारिणः परमात्मनि अत्युत्कटा भक्ति भवति, किंच यादृशी भक्ति परमात्मनि ज्ञायते तादृश एव ती भक्ति आचार्येऽपि जायते। तस्यैव अधिकारिणः पुरुषस्य अस्याम् उपनिषदि उक्ताः ये केचनापि अर्थाः वर्तन्ते ते सम्यक् प्रकाशिताः भवन्ति। अनेन मन्त्रेणायम् अर्थः अभिहितो वर्तते यत् ज्ञानप्राप्तये परमात्मा आचार्योः उभयोः एव भक्ति कर्तव्या। यदि परमात्मनि भक्ति नहीं भवति इति चेत् आचार्ये उपनिषत्सु प्रोक्ताः ये केचनापि अर्थाः वर्तन्ते तेषाम् अर्थानां सम्यक् रूपेण ज्ञानं नहि जायते। एतदर्थमेव भगवान् रामानुजाचार्यः पूर्वं भगवन्तम् उक्त्वा तदनन्तरम् आचार्याणामस्तौति। सः वक्ति, आचार्यः वक्ति, पाराशर्यवचःसुधामुपनिषद्दुग्धाब्धिमध्योद्धृताम् संसाराग्निविदीपनव्यपगतप्राणात्मसञ्जीविनीं पूर्वाचार्यसुरक्षितां बहुमतिव्याघातदूरस्थिताम् आनीतां तु निजाक्षरैस्तु मनसो भौमः पिबन्तन्वहम्। अस्मिन् श्लोके आचार्यः वक्ति, हे भौमाः सुमनसः। सुमनसः शब्दः सज्जनवाचकः, देववाचकः, किंच विदुषां वाचकः। परन्तु अत्र भौमाः सुमनसः इति अभिहितं वर्तते। भौम शब्दः विशेषण रूपेण वर्तते। विशेषणं किं करोति? विशेषणं व्यावर्तनं करोति। अनेन विशेषणेन संलग्नोऽयं सुमनस शब्दः ब्राह्मणानां वाचकः भवति, किंच भगवद्भक्तानामपि वाचकः भवति। हे भौमाः, भुवे भवा भौमाः, हे भौमाः पृथिव्यां यायमानाः देवाः, ब्राह्मणाः विद्वांसः भगवद्भक्ताः, भौमाः सुमनसः अन्नभं पिबन्ति। अह अह अन्नभम्। अनु इति उपसर्गो वर्तते। अह शब्दः दिनस्य वाचकः इति कालवर्गे अमरकोशो वर्तते।
अह अह इत्युक्ते प्रतिदिनम् इत्यर्थः। अव्ययीभावसमासः प्रतिदिनं पानं कुर्वन्तु, प्रतिदिनं पिबन्तु इत्यर्थः। कञ्चपानमिति चेत् तदा वक्ति पाराशरीयवचस्सुधाम्। पराशरस्य अपत्यं पुमान् पाराशर्यः। महर्षि पराशरस्य पुत्रः वर्तते भगवान् बादरायणः व्यासः। एतस्मादेव कारणात् पराशरस्य अपत्यं पुमान् पाराशर्यः। पाराशरस्य वचांसि सुधा। पराशरस्य वचांसि किं रूपाणि वर्तन्ते? ब्रह्मसूत्ररूपाणि, शारीरकमीमांसारूपाणि। ब्रह्मसूत्राणि महर्षिणा पराशरेण कृता वर्तन्ते। पराशर पाराशर्यो महान् भेदः। पराशर शब्दः महर्षि पराशरस्य वाचकः। पाराशरः महर्षि बादरायणस्य वाचकः, व्यासस्य वाचकः भवति। तो पाराशर्य इत्युक्ते महर्षि व्यासस्य वचांसि वसुधा। तदेव पाराशर्यवचस्सुधाम् उपनिषत् दुग्धाब्धि मध्योद्धृताम् इत्युक्ते येन प्रकारेण कथनस्य अयम् अभिप्रायो वर्तते। सुधा इव सुधा। सुधा शब्दः अमृतस्य वाचकः। सुधा शब्दः अमृतस्य वाचकः भवति। सुधा किं करोति? सुधायाः पानं कृत्वा देवाः अमृताङ्गताः इति वेदस्य मन्त्रो वर्तते। अपान सोमः अमृता अभूम इति। इयमपि सुधा अमृतत्वं नयति, किञ्च वेदानां रूपया सुधा भवति। सा सुधा तस्मै कालाय भवति। देवाः अमराः भवन्ति। देवाः अमराः भवन्ति इति कथनस्य अयम् आशयो नास्ति। तेषां मृत्युं नहि जायते। देवाः अपि म्रियन्ते, इन्द्रस्यापि मृत्युर्भवति। शास्त्रं वक्ति बहुन्द्रसहस्राणि देवानां च युगे युगे कालो हि समतीतानि कालो हि दुरतिक्रमः। ब्राह्मणः चतुर्मुखस्य एकस्मिन् दिवसे 14 संख्याकाः इन्द्राः म्रियन्ते। 14 संख्याकाः मनवः अपि म्रियन्ते। अतएव इयम् अपरा कथा वर्तते यत् अमृतपानं कृत्वा देवाः मनुष्यापेक्षया अधिककालं यावत् जीवन्ति, परञ्च तेषां मृत्युः नहि जायते इति वक्तुं न शक्यते। तेषां मृत्युः जायते एव। परञ्च इयं या पाराशर्यवचस्सुधा वर्तते तस्याः पानकरणेन तु अमृतत्वं लभते, मुक्तिरेव जायते, कदापि मृत्युः नहि भवति। कस्मात् कारणात् इति चेत् अस्याः सुधापानेन इत्युक्ते निरन्तरश्रवणकरणेन यस्य ज्ञानम् उत्पद्यते तेन ज्ञानेन द्वारा मुक्ति जायते। संजातायां मुक्तोजीवाः नित्याः भवन्ति, आविर्भूतगुणाष्टकाः भवन्ति, भगवल्लोके निवसन्ति ते। अतः देवानाम् अमृतापेक्षया इयं या पाराशर्यवचस्सुधा वर्तते ता सुधा अतीव उत्कृष्टकोटिका वर्तते। तदेवाः पाराशर्यवचस्सुधा। येन प्रकारेण देवानां या सुधा वर्तते सा सुधा क्षीरार्णवा निर्गता भूत्। अस्याः सुधायाः पाराशर्यवचस्सुधा उत्पत्ति कुतः संजाता इति चेत् तदा आचार्यो वक्ति, भगवान् रामानुजाचार्यो वक्ति, उपनिषत् दुग्धाब्धि मध्योद्धृता इयं सुधा वर्तते। उपनिषदः एव दुग्धाब्धि। येन प्रकारेण दुग्धाब्धि सात्विको वर्तते तेनैव प्रकारेण उपनिषत्सु परम सात्विका वर्तन्ते। परमात्मपरायणत्वात् दुग्धाब्धयितुं देवानामपि गतिसंजाता, दैत्यानामपि तत्र सम्मिलिता सन्तः अमृतोधारण कृतवन्तः। तेन दोषसम्पन्न संजातः। सा सुधा दोषदूषितः। तत्र असुराणां संबन्धो संजाता।
परं तमोगुणाः तामसाः ते दैत्याः वर्तन्ते तेऽपि दैत्याः तत्र सम्मिलिता भुवनसमुद्रमन्थने परञ्च अस्याः अमृतसागरे तु ये वेदाः पुरुषाः वर्तन्ते ते एव प्रवेशं कुर्वन्ति वेदान्ताध्ययनं तु परं सात्विकता भवति तत्र दोषस्य लेशोऽपि नहि जायते एतस्मादेव कारणात् इमाः सर्वाः उपनिषदः परमात्मपराः वर्तन्ते परमात्मनः एव श्रुतिशिरसु धारयन्ति अस्मिन् यन्मूर्ध्नमस्फुरत् शिरस्सु च भाति अस्मिनिति श्रीमद्यामुनाचार्येण अभिहितम् किञ्च उपनिषद्दुग्धाब्धिरूपा इयं सुधा वर्तते तथापि सुधां पिबन्तु अन्वहम् उपनिषद पाराशरीयवचस्सुधाम् उपनिषद्दुग्धाब्धिमध्योद्धृताम् उपनिषदांसि परं सात्विकता कस्मात् कारणात् भवतीति चेत् तत्र अभिहितं ब्रह्मणि उपनिषण्णाः उपनिषदः ब्रह्मणि इत्युक्ते परमात्मनि एव स्थिताः उपनिषदाः भवन्ति परमात्मपरायणा एव परमात्म व्यतिरिक्तस्य कश्चन अन्यस्य अर्थस्य प्रतिपादनम् एव नहि कुर्वन्ति यद्यपि तत्र चेतनानाम् अचेतनानाम् अपि वर्णनं वर्तते परञ्च तत् वर्णनं परमात्मतत्त्वनिरूपणायैव भवति यस्मात् कारणात् तस्मादेव कारणात् तेषां चेतनानाम् अचेतनानां वर्णनं कृतं भवति उपनिषत्सु पाराशर्यवचस्सुधाम् उपनिषत् दुग्धाब्धिमध्योद्धृताम् तस्याः पूर्वाचार्यसुरक्षितां तस्याः देवानां या सुधा वर्तते सा सुधा देवगुरुणा किलिता वर्तते किलनं कृतं येन कश्चनापि जीवः सामान्यतः न उपलभ्येत तस्योपलब्धिः समेषां कृते नहि जायते तस्याः संरक्षणं राक्षसाः एव कुर्वन्ति राक्षसः एकः वर्तते सः इन्द्रस्य सहायकः अतः इन्द्रस्य आज्ञां विना यः कश्चन आयाति तदा सः दृष्टेव दृष्ट्वा भस्मसात् करोति एतादृब्धः भयङ्करः सः राक्षसः वर्तते अग्निः प्रावरणं वर्तते तत्र निरन्तरम् अग्निं तत्र प्रज्वलितो भवति अतएव देवगुरुणा कीलिता वर्तते कीलनं कृतं सुरक्षिता वर्तते अस्याः सुधायाः पाराशर्यवचसुधा केन प्रकारेण रक्षिता इति चेत् तदा पूर्वाचार्यसुरक्षिता ये पूर्वाचार्याः वर्तन्ते लक्ष्मीनाथसमारम्भां नाथयामुनमध्यमाम् अस्मदाचार्यपर्यन्तां वन्दे गुरुपरम्पराम् ये पूर्वाचार्याः वर्तन्ते आचार्याणां परम्परा वर्तते श्रीराममिश्रस्वामिनम् आरभ्य श्री यामुनाचार्यपर्यन्ता ये आचार्याः सन्ति श्रीनाथयामुनमध्यमाम् इति अभिहितं वर्तते मध्यमन्यायेन श्रीयामुनाचार्येण दार्शनिकता श्रीनाथमुनिस्वामी न्यायतत्त्वनामकं ग्रन्थः कृतोऽभूत् अतएव एभिः आचार्यैः तेषां ग्रन्थानां प्रणयेन द्वारा इयं ब्रह्मसूत्ररूपं यद्भिः अमृतं वर्तते तत्तु संरक्षणं कृतं पूर्वाचार्याः सुरक्षिता इयं वर्तते पूर्वाचार्याः स्वग्रन्थनिर्माणद्वारा अस्याः सुधायाः संरक्षणम् अकार्षीत् तदेवाः पूर्वाचार्यसुरक्षितां बहुमतिव्याघातदोरस्थितां किञ्च अग्रे वक्ति बहुमतिव्याघातदोरस्थिताम् यद्यपि पूर्वाचार्याः संरक्षणं तु कृतं
परञ्च अस्याः सुधायाः विषये अनेके प्रकारकाः बहुमतयः सञ्जाताः, उपदृष्टयः सञ्जाताः। तैः किं कृतं? बहुमतः अनेके प्रकारकाः बुद्धयः सन्ति तेषां। बहुमति बहूनां मति बहुमति अथवा बहव्य मतयः बहुमति। अनेके व्याख्याकाराः सञ्जाताः। श्रीमद्याम्नाचार्येण आत्मसिद्धि नामके ग्रन्थे अभिहितं यत् अनेकेषाम् आचार्याणां कृतप्रबन्धैः इत्युक्ते अनुकूलप्रतिकूलशास्त्रनिर्माणेन द्वारा अस्याः सुधा इयं या सुधा वर्तते पूर्वाचार्यसुरक्षितां बहुमती तेषां परस्परं व्याघातः। एकः वदन्ति एतादृशः परमात्मा वर्तन्ते, अपरे च ते वदन्ति एतादृग्धः परमात्मा वर्तन्ते। केचन वदन्ति निर्गुणोऽपीत्यादिना, केचन ज्ञानमात्रेणैव मुक्तिं संजायेत, केचन उपासनद्वारा। अनेके प्रकारकाः विघ्नाः बाधाः परस्परं व्याघातरूपाः परस्परं विरुद्धाः सञ्जाताः। तेन किम् अभूत्? दूरस्थिताः इत्युक्ते दूरङ्गताः। तदेवाः पूर्वाचार्यसुरक्षितां बहुमति व्याघातदूरङ्गताः। कस्मात् कारणात् इति चेत् निर्णयाभावात्, विरोधियो आचार्यसम्भवात्। अतएव नियमो हि वर्तते कस्मिन् एव अर्थे कश्चनाभिप्रेक्षावतः पुरुषस्य प्रवृत्तिर्जायते यो हि अर्थः निर्णतो भवति। किंच यावत् कालपर्यन्तम् आत्मनः स्वरूपं किं, परमात्मनः स्वरूपं किम्, आत्मपरमात्मनोः कीदृशः सम्बन्धः, परमात्मनोपलब्धेः केन कानि साधनानि वर्तन्ते इत्यादिकानाम् अर्थानां यावत् कालपर्यन्तं निर्णयं नहि जायते तावत् कालपर्यन्तं कश्चनाभिप्रेक्षावतः पुरुषस्य प्रवृत्तिर्नोपपद्यते। सा प्रवृत्तिराभावात् सा च सुधा दूरङ्गताः, दूरङ्गताः तदा किम् अभूत्? दूरङ्गताः तदा किम् अभूत्? तदेवाः बहुमति व्याघातदूरस्थिता। पुनः वक्ति आनीता निजाक्षरैः सुमनसो तदा इयं सुधा पूर्वाचार्यसुरक्षिता दूरङ्गता वर्तते। सेयं सुधा निजाक्षरैः इत्युक्ते अस्य श्रीभाष्यग्रन्थस्य अक्षरैः वर्तते। अस्यैः श्रीभाष्यग्रन्थस्य अक्षरैः पुनः आनीता वर्तते। निजाक्षरैः इत्युक्ते अस्य श्रीभाष्यग्रन्थस्य अक्षरैः पुनः आनीता वर्तते। केन प्रकारेण इति चेत् श्रीभाष्यस्य आदायव भगवान् रामानुजाचार्यो वक्ति भगवद्बोधायन कृतां विस्तीर्णां ब्रह्मसूत्रवृत्तिं पूर्वाचार्याः संचिक्षिपोः तन्मतानुसारेण सूत्राक्षराणि व्याख्यास्यन्ते इति प्राह। सूत्राक्षराणां व्याख्यानद्वारा भगवान् रामानुजाचार्यः तां सुधाम् आनीतवान् इत्यर्थः। आनीतां निजाक्षरैः केन साधनेन द्वारा? निजाक्षरैः इत्युक्ते श्रीभाष्यस्य वाक्यैः इत्यर्थः। आनीतां निजाक्षरैः एतादृग्धः या वचः सुधा वर्तते तां वचः सुधा हे भौमाः सुमनसः मुमुक्षवः जीवाः प्रतिदिनं पानं कुर्वन्तु। इदं द्वितीयं मङ्गलाचरणं श्रीभाष्यग्रन्थस्य वर्तते। अस्मिन् मङ्गलाचरणे आचार्यस्य स्तुतिकृता वर्तते। आचार्यस्य स्तुतिद्वारा आचार्यकृपा सम्भवित्री इति मनसि कृत्य भगवान् रामानुजाचार्यः अस्य श्लोकस्य प्रणयनम् अकारयत्।
तदनन्तरम् अस्य श्रीभाष्यग्रन्थस्य भूमिका वर्तते, पुष्पिका वर्तते, सन्दर्भित्यर्थः। भगवद्बोधायन कृतां विस्तीर्णां ब्रह्मसूत्रवृत्तिं पूर्वाचार्याः संचिक्षिपोः तन्मतानुसारेण सूत्राक्षराणि व्याख्यास्यन्ति। अद्य एतावन्मात्रम्, अग्रे वदिष्यामि। जय श्रीमन्नारायण।